इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य मुम्बई नगर्यां ग्लोबल फिनटेक फेस्ट इत्याख्ये महोत्सवे भारतदेशस्य फिनटेक कौशलं प्रतिपादितवान्। उक्तवान् च यत् वित्तीय सेवाः सुदृढीकर्तुं फिनटेक इत्यनेन क्षेत्रेण महत्वपूर्ण भूमिका निभालिता। प्रधानमन्त्री महाराष्ट्रस्य पालघर जनपदे वाधवन जलपोतस्थानकस्यापि आधारशिलां स्थापितवान्। विदेशमन्त्री डॉ एस जयशंकरः अद्य प्रोक्तवान् यत् पाकिस्तानदेशेन सह साम्प्रतं निर्बाधगत वार्तायाः युगः अवसीयते, यतो हि कार्याचरणस्य परिणामाः भवन्ति इति। अपि च पेरिसनगरे प्रचल्यमानासु पैरालम्पिक क्रीडासु भारतस्य अवनी लेखरा इत्येषा महिलानां 10 मीटरात्मक्यां एयर राइफल प्रतिस्पर्धायां स्वर्णपदकं विजितवती। तत्रैव मोना अग्रवालः 28,200.7 इति अंकैः सह कांस्यपदकं विजितवती। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य महाराष्ट्रस्य मुम्बई नगर्यां ग्लोबल फिनटेक फेस्ट महोत्सवे 24,200 वर्षे अस्मिन् वैश्विक समारोहे फिनटेक प्रगतिविषयं प्रति ध्यानाकर्षयित्वा अवदत् यत् भारतस्य फिनटेक इति सम्पूर्णे विश्वे जनजीवनस्य सुगमतायै कार्यं करोति। अपि च सः उक्तवान् यत् भारतद्वारा फिनटेक इति इदं स्वीकरणं गतिमापनदृष्टयोः विश्वे अन्यतमम् अस्ति। एतेन कारणेन समग्रस्य विश्वस्य तात्कालिकं प्राविधिकं क्रयं विक्रयम् इति भारते जातमस्ति। भारतदेशे फिनटेक इत्यनेन माध्यमेन यत् परिवर्तनं जातं तत् केवलं प्रौद्योगिकपर्यन्तं सीमितं नास्ति। इत्यस्य सामाजिक प्रभावम् अतिव्यापकमस्ति। फिनटेक द्वारा ग्रामनगरयोः मध्ये व्यापकं दूरीं दूरीकर्तुं सेतोः निर्माणस्य कार्यमपि जातम्। श्रीमोदी अवदत् यत् फिनटेक इत्यस्य वित्तीय सेवानां लोकतन्त्रीकरणे महती भूमिका अस्ति। एतदनन्तरं प्रधानमन्त्री राज्यस्य पालघर जनपदे वाधवन जलपोतस्थानकस्यापि आधारशिलां स्थापितवान्। असौ विभिन्नासां मत्स्यपालन परियोजनानाम् उद्घाटनं विहितवान्। अथ च मत्स्यपालकेभ्यः धीवरेभ्यः नियन्त्रणोपकरणानि, कृषक ऋण प्रपत्रं च वितरितवान्। अत्रावसरे प्रधानमन्त्री प्रावोचत् यत् विगतेषु 10 वर्षेषु भारतस्य तटेषु विकासेनापि जलपोतस्थानकानाम् आधुनिकीकरणं कृतम्, अपि च जलमार्गाः विकसिताः जाताः। अस्मिन् दिशि लक्षात्मककोटिरूप्यकाणां निवेशो अपि जातः, येन युवभ्यः लाभः, नवीनावसराः मेलिष्यन्ति। विदेशमन्त्री डॉ एस जयशंकरः अद्य प्रोक्तवान् यत् पाकिस्तानदेशेन सह निर्बाधगत वार्तायाः युगः अवसीयते। तेन सबलं प्रतिपादितवान् यत् कार्याचरणस्य परिणामाः भवन्ति। डॉ जयशंकरः वार्ताम् इमां नवदिल्ल्याम् एकस्य पुस्तकस्य विमोचन समारोहे उक्तवान्। असौ अत्रावसरे भणितवान् यत् भारतं केषुचिदपि प्रसंगेषु निष्क्रियं नास्ति। बांग्लादेशस्य प्रसंगम् अवलम्ब्य विदेशमन्त्रिणा निगदितं यत् पारस्परिक कल्याणाय भारतेन ध्यानं प्रदीयते। मालदीवदेशेन सह भारतस्य सम्बन्धेषु डॉ जयशंकरः प्रोदीरितवान् यत् मालदीवदेशं प्रति भारतस्य दृष्टिकोणे वैषम्यता अस्ति। समावेशी देशैः प्रत्येकं देशस्य स्थितिः वैषम्ययुता एव भविष्यति इत्यपि तेनोक्तम्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सीमवर्तीषु क्षेत्रेषु शान्तिं स्थापयितुं भारत चीन देशौ निर्णयम् अकुरुताम्। उभौ देशौ पुनः उक्तवन्तौ यत् पुनः स्थापनं वास्तविक नियन्त्रण रेखायाः सम्मानं द्वैपाक्षिक सम्बन्धेषु सामान्यस्थितेः पुनः स्थापनस्य आवश्यकम् आधारो अस्ति इति।
भारत चीन सीम विषयेषु परामर्शाय समन्वयाय च कार्यतन्त्रस्य 31तमं सम्मेलनं ह्यः बीजिंग नगरे समायोजितम्। विदेश मन्त्रालयस्य संयुक्त सचिवः पूर्वैशियायाः गौरंग लाल दासः भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं कृतवान्। विदेश मन्त्रालयानुसारि उभौ पक्षौ वास्तविक नियन्त्रण रेखायां स्थितिं विषये मुक्तं रचनात्मकं दूरदर्शिनं च विचाराणाम् आदान प्रदानं कृतवन्तौ, येन भिन्नाभिप्रायेन न्यूनीकर्तुं प्रलम्बितानां विषयाणां शीघ्रं समाधानम् अन्वेष्टुं च शक्यते। प्रधानमन्त्री नरेन्द्र मोदी श्वः प्रातः नवदिल्ल्याः भारत मण्डपम स्थाने जनपद न्यायपालिकायाः राष्ट्रिय सम्मेलनस्य उद्घाटनं करिष्यति। अत्रावसरे प्रधानमन्त्री सर्वोच्च न्यायालयस्य स्थापनायाः 75तमवर्षस्य सम्पूर्त्यवसरे प्रेष्यपत्रस्य मुद्रायाः च अनावरणं करिष्यति। अवधेयं वर्तते यत् सर्वोच्च न्यायालयद्वारा आयोजिते एतस्मिन् द्विदिवसात्मके सम्मेलने आधारभूत संरचनां, समावेशि न्यायालय कक्षं, न्यायिक सुरक्षां, प्रतिवेदन प्रबन्धनं, प्रशिक्षणं च समाश्रित्य जनपद न्यायपालिकायाः विषयेषु आश्रितानि 5 सत्राणि प्रमुखतया सुनिश्चितानि। औद्घाटनिक सत्रे मुख्य न्यायाधीशः, केन्द्रीय विधि न्याय मन्त्री च उपस्थितौ भविष्यतः। प्रधानमन्त्री नरेन्द्र मोदी श्वः दृश्य श्रव्य परान्तर्जालीय माध्यमेन अपराह्ने 3 वन्दे भारत रेलयानेभ्यः हरितध्वजं प्रदर्शयिष्यति। मेक इन इण्डिया आत्मनिर्भर भारत इत्युपक्रमयोः अन्तर्गतं निर्मितानि एतानि 3 वन्दे भारत रेलयानानि 3 मार्गेषु मेरठ लखनऊ, मदुरै बेंगलुरू, चेन्नई नागरकोइल इत्येतेषु सम्पर्क सौविध्यं परिमार्जितं करिष्यन्ति। एतानि नवीनानि रेलयानानि 3 राज्येषु यथा उत्तरप्रदेश, तमिलनाडु, कर्णाटकेषु जनेभ्यः यात्रायाः विश्वस्तरीय साधनं, गतिं, सौख्यं च प्रदास्यन्ति। अपि च नियमित यात्रिणां, व्यापारिणां, छात्रसमुदायानां अत्यावश्यकतां सम्पूरयितुं रेलसेवायाः एकस्य अभिनवस्य मानकस्यापि शुभारम्भं करिष्यन्ति। झारखण्ड राज्ये हेमन्त सोरेन प्रशासने झारखण्ड मुक्ति मोर्चा दलस्य विधायकः रामदास सोरेनः मन्त्रिपदभारं स्वीकृतवान्। घाटशिलातः विधायकः एषः राज्यमन्त्रिमण्डले पूर्वमुख्यमन्त्रिणः चम्पई सोरेनस्य स्थाने आगतः। राज्यस्य राजभवने सन्तोषकुमार गंगवारः रामदास सोरेनाय मन्त्रिपदाय शपथवचनं प्रदत्तवान्। अत्रावधौ मुख्यमन्त्रिणं हेमन्त सोरेनं समेत्य अन्ये च जनाः उपस्थिताः आसन्। भारतर्तु विज्ञान विभागेन आगामिषु 3 दिवसेषु ओडिशा, तटीयान्ध्रप्रदेश, छत्तीसगढ़, विदर्भ, तेलंगाना क्षेत्रेषु अतीव प्रचण्ड वृष्टेः पूर्वानुमानं प्रख्यापितम्। विभागेनोक्तं यत् गुजरातस्य, विदर्भस्य च केषुचित् स्थानेषु एतादृशी परिस्थितिः अपि स्थास्यति। तथा च कच्छ क्षेत्रे निर्मितः प्रबल वायु क्षेत्रः चक्रवातरूपेण परिवर्तयित्वा पूर्वोत्तर अरब सागरे पाकिस्तानं प्रति गन्तुं शक्नोति। अपि च क्रीडावार्तायां पेरिसनगरे प्रचल्यमानासु पैरालम्पिक क्रीडासु भारतस्य अवनी लेखरा इत्येषा महिलानां 10 मीटरात्मक्याम् एयर राइफल प्रतिस्पर्धायां स्वर्णपदकं विजितवती। तत्रैव मोना अग्रवालः 28,200.7 इति अंकैः सह कांस्यपदकं विजितवती। अपरत्र लक्ष्यभेदकः क्रीडकः मनीष नरवालः पुरुषाणां 10 मीटरात्मके एयर पिस्टल इत्याख्ये द्वन्द्वे अन्त्यचक्रे समाविष्टः इति वार्ताः।